मङ्गलं देवदेवाय राजराजाय मङ्गलम् मङ्गलं नादनादाय कालकालाय मङ्गलम् मङ्गलं कार्तिकेयाय गङ्गापुत्राय मङ्गलम् मङ्गलं जिष्णुजेशाय वल्लीनाथाय मङ्गलम् मङ्गलं शम्भुपुत्राय जयन्तीशाय मङ्गलम् मङ्गलं सुकुमाराय सुब्रह्मण्याय मङ्गलम् मङ्गलं तारकजिते गणनाथाय मङ्गलम् मङ्गलं शक्तिहस्ताय वह्निजाताय मङ्गलम् मङ्गलं बाहुलेयाय महासेनाय मङ्गलम् मङ्गलं स्वामिनाथाय मङ्गलं सरजन्मने अष्टनेत्रपुरीसाय षण्मुखायास्तु मङ्गलम् कमलासनवागीस वरदायास्तु मङ्गलम् श्रीगौरिगर्भजाताय श्रीकण्ठतनयाय च श्रीकान्थभागिनेयाय श्रीमत्स्कन्दाय मङ्गलम् श्रीवल्लिरमणापाद श्रीकुमाराय मङ्गलम् श्रीदेवसेनाकान्ताय श्रीविशाखाय मङ्गलम् मङ्गलं पुण्यरूपाय पुण्यश्लोकाय मङ्गलम् मङ्गलं पुण्ययशसे मङ्गलं पुण्यतेजसे।